అందరికీ శ్రీమాత్రే నమః. సౌందర్యలహరిలోని 32వ శ్లోకం చదువుతున్నాను వినండి. శివశక్తి కామః శితిరతరవిః శీతకిరణః స్వరోహం సశక్రః తదను చ పరామారహరయః అమీహృల్లేకాభిः తిసృభిరవసానేషు ఘటితాः భజन्ते वर्णास्ते तव जननि नामावयवतां शिवः शक्ति कामः क्षिति रथ रविः शीत किरणः शिवः शक्ति कामः क्षितिरथ रविः शीत किरणः शिवः शक्ति कामः क्षितिरथ रविः शीत किरणः शिवः शक्ति कामः क्षितिरतरविशीतकिरणः स्मरो हंस शक्रः तदनु च परामार हरयः स्मरोऽहं सशक्रः तदनु च परामारहरयः स्मरोऽहं सशक्रः तदनु च परामारहरयः स्मरोऽहं सशक्रः तदनु च परामारहरयः अमी हृल्लेकाभिः तिसृभिरवसानेषु घटिताः अमीहृल्लेकाभिः तिसृभिरवसानेषु घटिताः अमीहृल्लेखाभिः तिसृभिरवसानेषु घटिताः अमीहृल्लेकाभिः तिसृभिरवसानेषु घटिताः भजन्ते वर्णास्ते तव जननि नामावयवताम् भजन्ते वर्णास्ते तव जननि नामावयवतां भजन्ते वर्णास्ते तव जननि नामावयवतां भजन्ते वर्णास्ते तव जननि नामावयवतां शिवः शक्तिः कामः क्षितिरतरविशीतकिरणः वरोऽहं सशक्रः तदनु च परामारहरयः अमीहृल्लेकाभिः तिसृभिरवसानेषु घटिताः भजन्ते वर्णास्ते तव जननि नामावयवताम्।